श्रीशिवस्तोत्रम् अभिलाष्टकम् एकं ब्रह्मैव अद्वितीयं समन्तं सत्यं सत्यं नेह नानास्ति किञ्चित् एको रुद्रो न द्वितीयोऽवतस्थे तस्मादेकं त्वां प्रपद्ये महेशं कर्ता हर्ता त्वं हि सर्वस्य शम्भो नानारूपेषु एकरूपोऽपि अपूर्वरूपः यद्वत् प्रत्यग्धर्म एको अपि अनेकः तस्मात् नान्यं त्वां विनेशं प्रपद्ये रज्जौ सर्पः सुक्तिकायां च रौप्यं नीरैः पूरैः तन्मृगाख्ये मरीचौ यद्वत् तद्वत् विश्वक्येशः प्रपञ्चः यस्मिन् ज्ञाते तं प्रपद्ये महेशम् तोयेस्तैत्यं दाहकत्वं च वह्नौ तापो भानौ शीतभानौ प्रसादः पुष्पे गन्धः दुग्धमध्ये अपि सर्पिः यत्तत् शम्भो त्वं ततः त्वां प्रपद्ये शब्दं गृह्णासि आश्रवाः त्वं हि जिघ्रेः अग्राणं त्वं व्यङ्गृहि आयासि दूरात् यक्षः पश्येह त्वं रसज्ञोऽपि अजिह्वः कः त्वां सम्यक् वेत्य अतः त्वां प्रपद्ये नोपेदत्वाम् ईश साक्षात् विवेद नो वा विष्णुः नो विधाता किलस्य नो योगीन्द्राः नेन्द्रः मुख्याच्च देवाः भक्तो वेदत्वाम् अतस्त्वां प्रपद्ये नो ते गोत्रहनेश जन्मापि नाख्य नो वा रूपं नैव शीलं न तेजः इत्थं भूतोऽपि ईश्वरः त्वं त्रिलोक्याः सर्वान् कामान् पूरयेः तद्भजे त्वां तत्तः सर्वं त्वं हि सर्वं स्मरारे त्वं गौरीशः त्वं च नग्नः अतिशान्तः त्वं वै वृद्धः त्वं युवा त्वं च बालः त्वं तत्त्वं यत्किं नासि अतः त्वां नतोऽहम्।